पितरतृष्टिकारृस्तोत्र अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्य इन्द्रादीनां न नेतारो दक्षमारीचयोस्तथां सप्तर्षिणां ने तान् नमस्यामि कामदान मन्वादीनां मुनिन्द्राणां सूर्यचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायवग्नोर्नभस्तथा द्यावापृथिव्योच्य तथा नमस्यामि कृताञ्जलिः देवर्षिणां जनयितृश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमसेहं कृताञ्जलिं प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलि नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पीतरं जगतामहम् अग्निरूपांस्त थैव्या नमस्यामि पितृनहम् मयं विश्वं यत एतदशेषता एतु तु तेजसी ये चैते सोमसूर्याग्निमूर्तया जगत्स्वरूपि न चैव तथा ब्रह्मस्वरूपिणा तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसा नमो नमो नमस्ते मे प्रसीदतु स्वदा भुजा